अथ श्री पृथ्वी गीता दशमोऽध्यायः विश्वेकत्व विभूति योगः। पृथ्वी माता उवाच भूय एव महाबाहो शृणु मे वचनं शुभं विश्वेकत्वस्य तत्त्वं ते वक्ष्यामि हितकाम्यया। नानारूपमिदं विश्वं दृश्यते ज्ञानचक्षुषा एकमेव तु तत्सर्वं मातृभावे प्रतिष्ठितं। यथा शाखां सहस्राणि वृक्षाद्येकात् भवन्ति तथा सर्वाणि भूतानि मत्त एव प्रवर्तते। अहमेव जगद्बीजं जीवनस्य सनातनं मदीयेन प्रसादेन सृष्टिचक्रं प्रवर्तते। आदित्यानां प्रभा मध्ये सूर्ये अहं तेजसा स्थिता शीतलत्वस्य मध्येऽहं चन्द्ररूपेण संस्थिता। नक्षत्राणां गणमध्ये ध्रुवोऽहं स्थैर्यरूपधृके कालचक्रस्य मध्येऽहं नित्यगत्या विराजते। पर्वतानां हिमशैलः स्थैर्येण मम विभूतिः महाशिलासु सर्वासु धैर्यरूपेण संस्थिता। नदीनां गंगिका पुण्या करुणास्रोते सायुता सर्वतीर्थेषु च स्निग्धा मातृभाव प्रकाशिनी। सागराणां महोदधिः गांभीर्येण मम स्मृतः अनंत जले निधानेषु शांतिरूपेण संस्थिता। वनानां मध्ये विस्तीर्णं जीवनस्य महद्दूरं प्राणिनां पोषणार्थाय मम प्रेम प्रकाशितं। वृक्षाणां मध्ये वटवृक्षः दीर्घजीवन हेतुकः छायादानेन लोकेऽस्मिन् मातृभावं प्रकाशयते। बीजानां सूक्ष्मरूपेण भवितव्यं निहितं मया अल्पे अपि बीजकणिकायां विश्वस्य रहसि स्थितं। पुष्पाणां सुगन्धेरूपा सौन्दर्येण विभाम्यहं फलानां पोषणशक्तिरे मम स्नेहस्य लक्षणं। पक्षिणां मध्ये गरुडो मुक्तभावस्य दायकः आकाशे स्वच्छन्दगत्या आत्मबलं प्रदर्शयते। मृगाणां मध्ये गौ शान्ता मातृ स्नेहस्य मूर्तिका पोषणे करुणायां च ममांशं धारयत्स्ययो। अश्वानां वेगरूपेण सिंहानां साहसे तथा मम शक्तिः प्रकाशेत जीवनस्य प्रवर्तनम्। ऋतूनां वसंत ऋतुः नूतनत्वस्य सूचकः सृष्टिः पुनर्जन्म भावं सर्वेषां दर्शयत्यसौ। वर्षासु जीवनधारा मेघरूपेण वर्तते शुष्कभूमिं पुनर्जीव्यं कृत्वा हर्षं प्रयच्छति। शरदि निर्मलं व्योम मनसः शुद्धिलक्षणं हेमन्तेर्धैर्यमत्युग्रं शिशिरं सहनं महते। ग्रीष्मस्य तापरूपेण तपस्याः शिक्षिका स्थिता दुःखेष्वपि धृतिं कर्तुं जीवान् सेयति सदा। एवं मदीया विभूतयः विश्वरूपे प्रकाशिता यः पश्यति सम्यग्येता समा सर्वत्र पश्यति। पृथ्वी माता उवाच मनुष्याणां विवेकेषु ज्ञानरूपेण संस्थिता येन सत्यं विजानन्ति तमहं बुद्धिरूपिणीं। हृदयानां प्रसादेषु प्रेमरूपा वसाम्यहम्। येन बध्यन्ते जनाः सर्वे स्नेहसूत्रेण शाश्वते। मातॄणां वात्सल्यभावे पितॄणां रक्षणे तथा गुरूणां ज्ञानदाने च मदीया शक्तिरुज्ज्वला। बालानां निष्कपटत्वे हास्ये च निर्मले सति अहं स्वच्छे प्रभा भूत्वा आनन्दं संप्रयच्छामि। साधूनां करुणाभावे तपस्विषु धृतो तथा
त्यागिनां निःस्पृहत्वे च मदीया विभूतिः स्थिताः। विद्यानां मध्ये सा विद्या या हिताय जगत्त्रये न केवलं विवादाय समे ज्योतिः सनातनी। विज्ञानानां च मध्येऽहं यत् कल्याणाय कल्पते लोभहिंसा विहीनं यत् तज्ज्ञानं मम वल्लभम्। शिल्पिनां कुशलेत्वेषु कृषकाणां श्रमे तथा कर्मयोगेषु सर्वेषु मम शक्तिः प्रवर्तते। गीतानां मधुरस्वरे काव्येषु रसधारया चित्तेषु रूपलावण्ये मम सौन्दर्यमस्ति। भाषाणां बहुरूपत्वे भाव एकः प्रतिष्ठितः। यथा नद्यः समुद्रं यान्ति तथा भावः समं मम। सभासु सत्यमुक्तीनां न्यायेषु समतासु च अहं धर्मस्वरूपेण मानवान् मार्गदर्शये। युद्धेष्वपि यदि धर्मः रक्षणाय प्रवर्तते तत्र धैर्यस्वरूपेण तिष्ठामि हृदि सज्जने। शान्तो च परमं तेजः क्षमायां बलमुत्तमम्। एतयोर्मध्ये वसाम्येव लोकमङ्गलकारिणीं। सहकार्ये समत्वे च परिवारस्य बन्धने विश्वबन्धुत्वभावे च मदीया चेतना स्थिता। अन्नदाता कृषकः श्रेष्ठो लोकपालनकारकः। तस्य श्रमस्वे देबिन्दुषु मम आशीर्वचो निहितम्। रोगिणां सेवकाये च दुःखितानां सहायिनः तेषां करकमलस्वेष मम कृपा प्रवर्तते। युवानां साहसे दिव्ये वृद्धानां चानुभवेषु उभेरैक्यमध्येऽहं प्रगतिं सम्प्रकल्पये। यः पश्यति मदीयं तेजः सर्वभूते गतेषु च न हिंसति न द्वेष्टि स मम प्रियतमो नरः। विश्वमेकं कुलं ज्ञात्वा सर्वान् भ्रातॄन् समं नयेते स एव विभूतिमेयं यथार्थं वेत्ति मानवः। नाहं केवल भूमिर्वा न केवलमिदं वपुः सर्वजीवे समायुक्ता चेतना विश्वधारिणीम्। एताः सर्वा विभूतयः मदीया कथिता शुभा। एकांशेन स्थितं विश्वं मातृशक्तेः सनातने। इति श्री पृथ्वी गीतायां विश्वेकत्व विभूति योगः नाम 10मो अध्यायः। ओम धरादेव्यै नमः। ओम धरादेव्यै नमः।